హరే కృష్ణ అండి శ్రీమన్నారాయణ్యము తొమ్మిదవ దశకము జగత్ సృష్టి ప్రకార వర్ణనము మూడవ రాగం స్థిత స కమలోద్భవస్తవహినాభిపంకేరుహే కుతస్విదిదమం బుదాబుదితమిత్యనాలోకయన్ तदीक्षणकुतूहलात् प्रतिदिशं विवृत्ता ननः चतुर्वदनतामगाद्विकसदष्टदृष्टं भुजां कृष्णा महानवविघूणितं कमलमेव तत् केवलं विलोक्ष्य तदुपाश्रयं तव तव तनुं तु नालोकयन् कयेश कमलोदरे महति स्विदिदमम्बुजं समजनीति चिन्तामगात् कृष्णाम् अमुष्यै सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेवरं दृष्टवान् कृष्णा ततः सकलनालिका विवरमार्ग गोमार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् कमलोदरे सुखनिषण्ण एकाग्रदीः समाधिबलमादधे कृष्ण शतेन परिवत्सरै दृढसमाधिबन्दो बन्दोलसत् कृतः स खलु पद्मनिसंभवः अदृष्टचरमद्भुतं तव हि रूपमन्त्रदृशा यचष्ट परितुष्टदीर्भुजगभोगभागाश्रयं कृष्णा किरीटमकुटोल्लसत्कटकहारकेयूरयु मणिस्फुरितमेखलं सुपरिभीतपीताम्बरं पीताम्बरं कलाय गलतलोलसत् कौसभं वपुस्तदयि भावये कमलजन्मने दर्शितम् कृष्णा श्रुतिप्रकरदर्शितप्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुषमुपैषिदिष्ट्या दृशोः पुरुषीयमासु मे निर्मितौ कर्मटाम् इति द्रुहिणवर्णित स्वगुण बृंहि मा पाहि माम् क्लभः स्वभुवनत्रये रचन दक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपक्ष भूयो विधे भवत्व किल सादनि च भक्तिरत्युत्खटेति युदीर्यगिरिमादधा मुदितचेत कृष्णा शतं कृतपस्ततः सकलु दिव्यसंवत्सरान् अवाप्य च तपो बलं मतिबलं च पूर्वादिकम् उदीक्ष्य किलकम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपातसी पीतवान् कृष्णा तवैव वा कृपया पुनः सरसि तेनैव सः प्रकल्प्य भुवनत्रयिं प्रवृते प्रजा निर्मितौ विदकृपा भरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयो क्षितैरीक्षितैः कृष्णा जगत्सृष्टिप्रकारवर्णनम् अन्य तमिदव दशकं समाप्तं हरे कृष्ण